विजय फल सिद्ध्यर्थं अस्मिन् शुभवासर शुभदिने श्री सद्गुरु सच्चिदानंद श्री शिरडी साईनाथ अनुग्रह सिद्धि द्वारा मम संकल्पित सद्गुरु प्रतिष्ठा महोत्सव कर्मणि सर्वेषां भक्तजनानां संकल्पित ग्रह होमाख्यं पंचसूक्त होमाख्यम आचार्य मुखेन करिष्ये। మైకి తెచ్చుకున్నా సూక్తాలు మంట ఆయన ఓం కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృణ్వన్నోతిభిः సీదసాదనగ్గ స్వాహా మహాగణపతయై నమః। ఓం ప్రణో దేవే సరస్వతీ వాజేభిర్వాజినీవతి ధీనామవిత్రియవత స్వాహా మహాసరస్వత్యాయేదన్నమః। సాయిబాబా వారి గాయత్రి ఒక 11 సార్లు। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం సాయీశ్వరాయ విద్మహే షిరిడీవాసాయ ధీమహి తన్నః సాయినాథ ప్రచోదయాత్ స్వాహా। ఓం అనేన శ్రీ సాయినాథ దివ్య మంత్ర సాయి గాయత్రీ హోమేన భగవాన్ సర్వాత్మక సర్వం శ్రీ సాయినాథ దేవత సుప్రీత సుప్రసన్న వరదా భవతు। అనేన ఆదిత్యాది నవగ్రహ దేవతా హోమం కరిష్యే। ఓం ఆకృష్ణేన రజసా వర్తమానాని మేచయన్నమర్జన్య హిరణ్యయేన సవితారథేన దేవో యాతి భువనాని పశ్యన్ స్వాహా। వృణీమహే హోతారం విశ్వవేదసం అస్య యజ్ఞస్య సుకృతజ్ఞ స్వాహా। కద్రుద్రాయ ప్రచేదసే మేధిష్టమాయ దవ్యసే ఓచేమశంతమగుం హృదే స్వాహా। ఆప్యాయస్య సమేతుతే విశ్వదः సోమవృష్ణియం భవావాజస్య సంగతే స్వాహా। అప్సు మే సోమో బ్రవీదంతర్విశ్వానభేషజ అగ్నిం చ విశ్వశంభవమాపశ్చ విశ్వభేషజే స్వాహా। గౌరీమిమాయ సలిలానతక్షత్యేకపదే ద్విపదే సా చతుష్పదే అష్టాపదే నవపదే బభూషే సహస్రాక్షరా పరమేభ్యోమన్ స్వాహా। అగ్నిర్మూర్ధాదివక్తృపద పృథివ్యా అయం అపాగం రేతాగం సుజిన్వది స్వాహా। స్యోనా పృథివి భవానురుక్షరా నివేశని ఇచ్ఛాన సర్మ సప్రధా స్వాహా।
क्षेत्रस्य पितना वैगुंहितेनेव जयामसि गामश्वं पोषयित्रवासनो मृडातीत्रसे स्वाहा उद्भद्य स्वाग्ने प्रतिजारुह्येन मिष्ट्रा पूर्ते सकुन्तुलेधा पितरं युवान् मन्वातागं सेत्वैदन्तमेतग् स्वाहा इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य भागं सुरे स्वाहा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो वृत्तात्यतिष्ठत्रिशाङ्गलग् स्वाहा बृहस्पते अतयधर्यो अर्हाद्युमद्विभातिकृतमज्जनेश यद्वेद यच्छपदत्त प्रजातदस्मासुत्रविनन्धे चित्रग् स्वाहा ब्रह्मविज्ञानं प्रथमं वरस्वाद्विषीमतस्रुचो वेन आवह स्वबुद्ध्या उपमा अस्य विश्वासदश्चय नमसदश्च विवस्वाहा इन्द्रं वो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवल स्वाहा शुक्रन्ते अन्यद्येदन्ते अन्यद्विषरूपे अहनीत्योरिवासि विश्वाहि मायावसुरावो भद्राते भूषण्यहरात्रस्त स्वाहा इन्द्राणी मासनार्षदपत्नी महमस्रवं नख्यस्या अपरञ्चन जरसामरते पदि स्वाहा इन्द्रमर्त्व इह पाहि सोमं इदाचार्याते विवत्सुदस्य तव प्रणेते तव सोरसर्मन्नाभिवासनिकमयस्य यज्ञा स्वाहा शम्बातो वाक्तरपावस्रुध स्वाहा यमाय सोमगुं सृत यमाय जुहुता हविः यमगुंह यज्ञा गच्छत्यग्निदौतो अरङ्कृत स्वाहा प्रजापतेन त्वदेतान्यज्ञो विश्वा जातान् परिता बभूव यत्कामास्तेजोहमस्तन्नास्तवयग्गुस्यां वतयोरयीनागु स्वाहा कयानश्चित्र आभुवधूते सदा वृहस्तखा कया सचिष्ठया वृता स्वाहा आयङ्गोः कृष्णिरक्रमेदसनन्मातरं पुनः पितरञ्च प्रियंसुव स्वाहा नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः स्वाहा केतुं कृण्वन्न केतवेपेशो मर्या समषद्भिरजायथा स्वाहा सचित्रचित्रं चितयो तमस्मै चित्रक्षत्रचित्रतमं वयोधां चन्द्रं दयं पुरवीरो बृहन्तं चन्द्रचन्द्राभिकृते इव स्वाहा ब्रह्मादेवानां पदवी कवीनां षड्विप्राणां महिषो श्येनो गृध्रानागस्वसि द्रवणानागुं सोमः पवित्रमत्येतरेभं स्वाहा तो वात्परभावस्पृह स्वाहा क्षमग्निरग्निभिस्करश्चन्नस्तपद सूर्यः शम्भातो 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 वात्परभावस्पृह स्वाहा ॐ क्षमग्निरग्निभिस्करश्चन्नस्तपद सूर्यः शम्भातो वात्परभावस्पृह स्वाहा यमाय सोमगुं सदत यमाय जुहुता हविः यमगुं हयज्ञो गच्छत्यग्निदूतो अरङ्कृत स्वाहा प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्तेजोहमस्तन्ना अस्तवयग्गुस्यामपतयोरयीनागु स्वाहा सदा वृधस्वघा
कया सुचिष्ठया आयंगो पृष्णिरक्रमे दशनन्मातरं पुनः पितरं च प्रयन्सु भस्वाहा नमो अस्तु सर्वेभ्यो ये केच पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्वेभ्यो नमः स्वाहा केतुं गन्वन्न केतवेपेशो मर्यावेशसे समुषद्भ्रजाय धा स्वाहा सचित्रचित्रं चितयोतमस्मै चित्रक्षत्रचित्रतमं वयोधां चन्द्रन्दयं पुरवीरो बृहन्तं चन्द्रचन्द्राभिर्गृणते यवस्तस्वाहा ब्रह्मादेवानां पदवे कवीनां ऋषद्विप्राणां महिषो श्येनो गृध्रानागस्वधर्वनानागं सोमः पवित्रमत्येतरेभं स्वाहा ओम अधिदेवता प्रत्यधिदेवता सहित आदित्यादिनवग्रह देवताभ्यै नमः 11 సార్లు జపా కుసుమ సంకాశంకాస్య పేయం మహాద్యుతిం नमो निर्मलभावज्ञं प्रणतोऽस्मि दिवाकरं स्वाहा शङ्काशङ्काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं स्वाहा जपाकुसुमशङ्काशङ्काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं स्वाहा जपाकुसुमशङ्काशङ्काश्यपेयं महाद्युतिं एकादशो प्रणतोऽस्मि दिवाकरं स्वाहा जपाकुसुमशङ्काशङ्काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं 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 प्रणतोऽस्मि दिवाकरं स्वाहा ओम सूर्यग्रहाय इदं नमः दधिशङ्कतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शिम्भोर्मकुटभूषणं स्वाहा दधिशङ्कतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शिम्भोर्मकुटभूषणं स्वाहा दधिशङ्कतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शिम्भोर्मकुटभूषणं स्वाहा जपाकुसुमशङ्काशं दधिशङ्कतुषारावं क्षीरोदार्णवसम्भवं शम्भोर्मकुटभूषणं स्वाहा दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा क्षिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा दधिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा ॐ दधिशङ्कतुषारावं तुषाराभं क्षीरोदार्णवसम्भवं नमामि शिशिरं सोमं शम्भोर्मकुटभूषणं स्वाहा ओम अधिदेवता प्रत्यधिदेवता सहित चंद्रग्रह देवताभ्यै नमः ओम धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभो कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभो कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभो कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभो कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभो कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा
धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभो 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 कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्वाहा देवता प्रत्यधिदेवता सहितादित्यादि नवग्रहाणां मध्ये अंगारकग्रहदेवताभ्यैदौ नमः ॐ बुधः प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधौ सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं स्वाहा देवता प्रत्यधिदेवता सहितादित्यादि नवग्रहाणां मध्ये बुधग्रहदेवताभ्यैदं नमः तदङ्गगुरुः देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवानां च ऋषीणां च गुरुकां च रसन्निभो बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा देवता प्रत्यधिदेवता सहितादित्यादि नवग्रहाणां मध्ये बृहस्पतिग्रहदेवताभ्यैदं नमः तदङ्गशुक्रग्रहः हिमकुन्दमृणालाभं दैत्यानां परमङ्गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमङ्गुरो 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 सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा
हिमकुन्दमृणालाभं दैत्यानां परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा हिमकुन्दमृणालाभं दैत्यानां परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं स्वाहा मार्तिभार्गवं प्रणमाम्यहम् आदित्यादि नवग्रहाणां मध्ये शुक्रग्रहदेवताभ्यैदौ नमः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रज छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा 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 नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रज छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा नीलाञ्जनसमाभासं रविपुत्रं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रज छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रज छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा प्रत्यतिदेवता सहित आदित्यादि नवग्रहाणां मध्ये विशेषतः श्री शनेश्वर ग्रह देवताभ्यैदौ नमः अर्धकायं महावीरं चन्द्रादित्यविमर्धनो सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं स्वाहा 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 ओक्तकायं महावीरं चन्द्रादित्यविमर्धनो सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं स्वाहा अर्धकायं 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 महावीरं चन्द्रादित्यविमर्धनो सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं स्वाहा देवता प्रत्यतिदेवता सहित आदित्यादि नवग्रह देवता मध्ये विशेषतः राहुग्रह देवताभ्यैदौ नमः पुष्पसङ्काशं तारकाग्रहमस्तकौ रौद्रं रौद्रात्मकं घोरं दङ्गायुधं प्रणमाम्यहं स्वाहा फलासपुष्पसङ्काशं रौद्रं रौद्रात्मकं घोरं दङ्गेदुं प्रणमाम्यहं स्वाहा फलासपुष्पसङ्काशं तारकाग्रहमस्तकौ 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 रौद्रं रौद्रात्मकं घोरं दङ्गेदुं प्रणमाम्यहं स्वाहा
ఫలాస పుష్ప సంకాశం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరంతం కేతుం ప్రణమామ్యహం స్వాహ ఫలాస పుష్ప సంకాశం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరం త్వం కేతుం ప్రణమామ్యహం స్వాహ అనేన ఆదిత్యాది నవగ్రహాణాం మధ్యే విశేషతః కేతుగణదేవతాభ్య ఇదన్నమః ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ శనిభ్యశ్చ రాహవే కేతవే నమః స్వాహ ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః స్వాహ ఆదిత్యాయ చ సోమాయ మంగళాయ బుధాయ చ గురుశుక్రశనిభ్యశ్చ రాహవే కేతవే నమః స్వాహ ఆదిత్యాది నవగ్రహదేవతాభ్య ఇదన్నమః అందరూ కూడా చెప్పండి అనేన మయా సంకల్పిత షిరిడీ సాయినాథ షిరిడీ సాయినాథ దివ్య విగ్రహ దివ్య విగ్రహ ప్రతిష్ఠా మహోత్సవ ప్రతిష్ఠా మహోత్సవ కాలేషు కాలేషు ద్వితీయ దివసే ద్వితీయ దివసే సాయంకాల ప్రదోషకాల హోమకాలే ఆదిత్యాది నవగ్రహ దేవతా ప్రీత్యర్థం మయా చరితం హోమో మతో దేవాలయే ప్రతిష్ఠిత ప్రతిష్టాపన మహోత్సవకాలే శనేశ్వర దేవత ప్రియత ఓం శాంతి